ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ತುಂಬಾ ಶುಭ ಸಂಯೋಗದ ದಿನವಿದು. ಏಕೆಂದರೆ ಇವತ್ತು ಶಕ್ತಿಶಾಲಿ ಯೋಗವಾದ ಇಂದ್ರಯೋಗ ಮತ್ತು ಶುಭ ನಕ್ಷತ್ರವಾದ ಪುಷ್ಯ ನಕ್ಷತ್ರದ ಶುಭ ಹಾಗೂ ದುರ್ಲಭ ಸಂಯೋಗವಾಗಿದೆ. ಇಂದ್ರಯೋಗವು ಅಪಾರ ಸಂಪತ್ತನ್ನು ಕೊಡುತ್ತದೆ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಅಪಾರ ಸಂಪತ್ತನ್ನು ಕೊಡುವ ಶಕ್ತಿಶಾಲಿ ಕುಬೇರ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ 2 ಪಟ್ಟು ಅಧಿಕ ಧನಲಾಭವಾಗುತ್ತದೆ. ವ್ಯಾಪಾರದಲ್ಲಿ ನಷ್ಟವಾಗುವುದಿಲ್ಲ, ಸಾಲಬಾಧೆ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಬದುಕಿನಲ್ಲಿರುವ ತಾಪತ್ರಯಗಳೆಲ್ಲ ದೂರವಾಗುತ್ತವೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ನಿಮಗೆ ಅತಿಸಾರ ಆಗುತ್ತಿದ್ದರೆ, ಅಂದರೆ ಭೇದಿಯಾಗುತ್ತಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಎಳೆ ಸೀಬೆಕಾಯಿಯನ್ನು ಕಟ್ ಮಾಡಿ ಅದನ್ನು ಒಂದು ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಬಿಸಿ ಮಾಡಿ ಕಷಾಯವನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ನಂತರ ಈ ಕಷಾಯವನ್ನು ಅರ್ಧ ಲೋಟ ಮಜ್ಜಿಗೆಯೊಂದಿಗೆ ಸೇವಿಸಿ. ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಭೇದಿ ಕಡಿಮೆಯಾಗುತ್ತದೆ. ಭೇದಿ ನಿಲ್ಲದಿದ್ದರೆ ವೈದ್ಯರನ್ನು ಸಂಪರ್ಕಿಸಿ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಕಾಪಾಡಿ ತಂದೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಅವ್ಯಯೋರ್ಚನ ಸಂಪ್ರೀತಃ ಅಮೃತಾಸ್ವಾದನ ಪ್ರಿಯಃ ಅಲಕಾಪುರ ಸಂವಾಸಿ ಅಹಂಕಾರ ವಿವರ್ಜಿತಃ. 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 ಅವ್ಯಯೋರ್ಚನ ಸಂಪ್ರೀತಃ ಅಮೃತಾಸ್ವಾದನ ಪ್ರಿಯಃ अलकापुरसंवासी अहङ्कारविवर्जितः। अव्ययोर्चनसम्प्रीतः अमृतास्वादनप्रियः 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 अलकापुरसंवासी अहङ्कारविवर्जितः।